नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। मायाकल्पितमात्रता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकः श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। श्रीगुरुभ्यो नमः। अज्ञानलक्षणं विचार्यमाणमस्ति। तत्र अनादिभावत्वे सति ज्ञाननिवर्त्यत्वम् इति यत् अज्ञानलक्षणं चित्सुखाचार्यैः उक्तं तत् विस्तरेण प्रतिपादितम्। ज्ञानत्वेन साक्षाज्ञाननिवर्त्यत्वम् इत्यपि लक्षणान्तरम् अस्ति। तस्य विस्तृतं निरूपणं सिद्धिकारैः न कृतं वर्तते। तृतीयं लक्षणं यत् न्यायामृतकारैः दूषितं तस्य इदानीम् उपपादनार्थं यत्नः क्रियते। ह्यः अस्माभिः इदं लक्षणम् आरब्धम् आसीत्। भ्रमोपादानत्वम् अज्ञानलक्षणम्। भ्रमनिष्ठ उपादेयता निरूपित उपादानता यत्र वर्तते तत् अज्ञानम् इति। भ्रमोपादानत्वम् अज्ञानलक्षणम्। झटिति ब्रह्मणि अतिव्याप्ति शंका भवितुम् अर्हति। अतः इदं लक्षणं कस्मिन् पक्षे इति आचार्यैः स्पष्टं निर्दिश्यते। पश्यन्तु, ब्रह्म उपादानं न, किन्तु विश्वस्य उपादानभूता या माया तस्याः मायायाः अधिष्ठानं ब्रह्म। ब्रह्मणि उपादानत्वं नास्ति। ब्रह्मणि उपादानत्वव्यवहारः अस्ति चेत् सः गौणः इति यः पक्षो वर्तते तस्मिन् पक्षे इदं लक्षणं योजनीयं वर्तते। यदि तु ब्रह्मणः मायायाश्च उपादानत्वं स्वीक्रियते तर्हि अचेतनत्वे सति भ्रमोपादानत्वम् इति लक्षणं कर्तव्यं। तथा सति ब्रह्मणि अतिव्याप्तिः आक्षेप्तुं न शक्यते। इदम् अस्माभिः ह्यः अन्ततो गत्वा चिन्तितम् आसीत्। अहं पङ्क्तिं पठामि, ततः परम् अद्यतनं विचारं पश्यामः। यद्वा भ्रमोपादानत्वम् अज्ञानलक्षणम्। इदञ्च लक्षणं विश्वभ्रमोपादानमायाधिष्ठानं ब्रह्म इति पक्षे न तु ब्रह्ममात्रोपादानत्वपक्षे ब्रह्मसहित अविद्योपादानत्वपक्षे वा। अतः ब्रह्मणि न अतिव्याप्तिः। इतरत्र तु पक्षे इत्युक्ते कः सः पक्षः? ब्रह्मसहित अविद्योपादानत्वपक्षः। तस्मिन् पक्षे इतरत्र तु पक्षे परिणामित्वेन अचेतनत्वेन वा भ्रमोपादानं विशेषणीयम् इति न दोषः। एतावत्पर्यन्तं ह्यः पठितम्। एतदुपरि केचन प्रश्नाः न्यायामृतकाराणां वर्तन्ते। पश्यन्तु, प्रथमतः अव्याप्तिः। कुत्र अव्याप्तिः इत्युक्ते अभावारोपनिवर्तक प्रमानिवर्त्ये अव्याप्तिः। पश्यन्तु, इदम् आचार्य
आचार्य, ब्रह्म मात्र उपादानत्व पक्ष कस्य अस्ति? ब्रह्म मात्र उपादानम् संक्षेप शारीरक आचार्याणां मतं भामती मतं च तेषां मते मायायाः द्वारकारणत्वं वा सहकारिमात्रत्वं वा इति सिद्धान्तलेशसङ्ग्रहे इमे पक्षाः उपपादिताः सन्ति। तर्हि तस्मिन् पक्षे इदं लक्षणं नैव योजनीयमस्ति इत्येव आशयः। हा, अस्माभिः अव्याप्तिः ज्ञातव्या वर्तते। पश्यन्तु, प्रसिद्धं स्थलं वर्तते घटवति भूतले घटाभावभ्रमो जातः इत्युक्ते तादृशस्थले घटाभावः अनिर्वचनीयः उत्पन्नः इति स्वीकर्तव्यम्। घटाभावः अनिर्वचनीयः उत्पन्नः इत्युक्ते अधिष्ठानचैतन्यविषयकम् अज्ञानं तत्र कारणम् इति अद्वैतिना वक्तव्यमेव। किन्तु अद्वैतिनां प्रक्रिया का? तदेव अज्ञानं ज्ञानाकारेण विषयाकारेण च परिणमते इति। पश्यन्तु, शुक्त्यवच्छिन्न चैतन्य विषयकमेव अज्ञानं रजताकारेण रजतभासाकारेण च परिणमते इतिवत् प्रकृते रजतस्थले अभावो वर्तते, घटाभावः। तर्हि घटाभावाकारेण यत् अज्ञानं परिणमते तदेव घटाभावाकार वृत्त्याकारेणापि परिणमते। ज्ञानं नाम प्रकृते अविद्यावृत्तिरूपं ज्ञानम् एव विवक्षितम् अस्ति। तर्हि किं जातं? तादृशम् एकम् अज्ञानं स्वीक्रियतां यत् अभावस्य उपादानं तदेव च अज्ञानं घटाभावभ्रमस्याप्युपादानम्। इदानीं भ्रमः इत्युक्ते ज्ञानविशेषः अविद्यावृत्तिः अत्र विवक्षिता वर्तते। किन्तु कः क्लेशः इत्युक्ते यदि एकमेव अज्ञानम् अभावाकारेण अभावाकार वृत्त्याकारेण च परिणमते इति वक्तव्यं, तर्हि कश्चित् क्लेशः अस्ति। कः क्लेशः इत्युक्ते अभावस्य उपादानम् इदम् अज्ञानम् इति वक्तव्यं खलु। अभावस्य उपादानम् इदम् अज्ञानं न भवितुमर्हति। अज्ञानस्य भावरूपत्वात् अभावं प्रति किञ्चित् उपादानमस्ति इत्येव एतावता पूर्वपक्षिणा नाङ्गीक्रियते इति स्थितिः। तर्हि इदानीम् अभावस्य इदम् अज्ञानम् उपादानं न भवति चेत् भ्रमस्यापि इदम् अज्ञानम् उपादानं न भवति इत्याशयः। यत्र अभावभ्रम निवर्तक प्रमा काचित् वर्तते, तया प्रमया किञ्चित् अज्ञानं निवर्तनीयम्। तद् अज्ञानं कीदृशं भवेत्? अभावस्य अपि उपादानं भवेत्, अभाव विषयक भ्रमस्यापि उपादानं भवेत्। किन्तु इदानीं किं जातं? तादृश प्रमया यत् अज्ञानं निवर्तते इति वक्तव्यं, तत् अज्ञानम् अभावस्य उपादानम् इति तु वक्तुमेव न शक्यते इति पूर्वपक्षिणां मनसि वर्तते। वस्तुतः अस्य समाधानम् अस्माभिरुक्तम्। अभावस्यापि अज्ञानम् उपादानं भवितुम् अर्हति। भावाभाव विलक्षणम् अज्ञानं भावस्याप्युपादानम् अभावस्याप्युपादानम्। तर्हि अभावनिरूपित उपादानत्वम् अत्र वर्तते चेत् भ्रमनिरूपित उपादानत्वम् अपि अत्र भवितुम् अर्हति। अतः न अव्याप्तिः इति विचारो वर्तते। विस्तरेण सिद्धिकारैः कुतः न निरूपितम् इत्युक्ते इदं प्रागेव अस्माभिः आदौ एव अयं प्रश्नः दृष्टः अस्ति इति कृत्वा अत्र तु एकया पङ्क्त्या अव्याप्तिकथनं तत् समाधानं च सिद्धिकारैः क्रियते। पश्यन्तु, पङ्क्तिं पठामि। नवा अभावारोप निवर्तक प्रमा निवर्त्ये अव्याप्तिः तस्यापि भ्रमोपादानत्वात्। एतावत्पर्यन्तम् अयं विचारः। इतः परं प्रकारान्तरेण प्रकारान्तरेण प्रश्नो वर्तते। किम् इत्युक्ते भ्रमे अज्ञानोपादानकत्वं न संभवति। भ्रमे अज्ञानोपादानकत्वं न संभवति। कुतः? अज्ञानं भवदुक्तप्रकारेण भावविलक्षणं खलु। तर्हि भावविलक्षणस्य अज्ञानस्य भ्रमनिरूपित उपादानत्वं न संभवति इति। भावविलक्षणस्य अज्ञानस्य
इति अज्ञानस्य एकं विशेषणं दत्तं खलु तद्विशेषणं हेतुगर्भविशेषणम् इति उच्यते हेतुगर्भविशेषणम् इत्युक्ते येन विशेषणेन हेतुः समर्प्यते तत् विशेषणं हेतुगर्भविशेषणम् प्राक् अहं कक्षायाम् इदम् उपपादितवान् धनवान् सुखी वर्तते इत्युक्ते धनवत्वं सुखं प्रति कारणम् इत्यपि अंशः प्रतीयते तर्हि धनवान् सुखी इत्यत्र धनवत्वम् इति यद्विशेषणं तद् हेतुगर्भविशेषणं तद्वत् प्रकृतेऽपि भावविलक्षणत्वम् इति अज्ञाने विशेषणमस्ति खलु इदं हेतुगर्भविशेषणं भ्रमस्य अज्ञानोपादानकत्वं न संभवति कुतः अज्ञानस्य भावविलक्षणत्वात् इति भ्रमस्तु भावरूपो वर्तते तस्य उपादानम् अज्ञानं भावविलक्षणं कथं भवेत् इत्येव प्रश्नः प्रश्नस्य उत्तरं बहुधा दत्तं किन्तु इदानीं प्रकारान्तरेण उत्तरं वक्तव्यम् अस्ति अतः अयम् आरम्भः अथवा पूर्वोक्तरीत्या इदं स्मरन्तु न्यायामृतकारैः तत्रापि अयमेव प्रश्नः कृतः अस्मिन् लक्षणेपि अयमेव प्रश्नः कृतः अस्माकं किं भाति इत्युक्ते सिद्धिकाराः पुनः पुनः वदन्ति इति किन्तु अत्र प्रसिद्धं समाधानम् इदमेव न्यायामृतकारैः येन क्रमेण प्रश्नाः कृताः तेन क्रमेण सिद्धिकारैरुत्तरमुच्यते यदि न्यायामृतकारैः सः प्रश्नः प्रथमे लक्षणेपि कृतः किन्तु तस्य किम् उत्तरं सिद्धिकारैरुच्यते इति तु तैर्न अवगतम् अतः तैः भ्रमोपादानत्वम् अज्ञानलक्षणम् इत्यत्र पुनरपि तादृशः एव प्रश्नः क्रियते अतः रिपिटिशन् इति नास्ति प्रश्नास्तु तैः कृताः एव अस्मिन् लक्षणे इमे प्रश्नाः सन्ति अस्मिन् लक्षणे इमे प्रश्नाः सन्ति अस्माभिः उत्तरं प्रागेव चिन्तितमिति कृत्वा कदाचित् अस्माकम् असङ्गतं वा पुनरुक्तिः इति वा भासेत किन्तु सः महान् दोषो नास्ति तथा च किं जातं भ्रमस्य भावत्वं वर्तते तर्हि भ्रमोपादानस्य अज्ञानस्य भावविलक्षणत्वं कथं भावविलक्षणस्य अज्ञानस्य भावरूपभ्रमं प्रति उपादानत्वं कथम् इति प्रश्नः तत्र मध्ये अवान्तरशङ्का कर्तुं शक्यते अज्ञानस्य भावविलक्षणत्वं वर्तते अतः अज्ञानं भावरूपस्य भ्रमस्य उपादानं न भवति इति त्वया उच्यते खलु भ्रमोऽपि भावविलक्षणः भवतु भ्रमः अपि भावविलक्षणः तस्य उपादानम् अज्ञानम् अपि भावविलक्षणं तर्हि कोऽपि दोषो नास्ति इति वक्तुं शक्यते खलु दोषः कदा आगतः भ्रमः भावरूपः तस्य उपादानम् अज्ञानं भावविलक्षणं तर्हि कथम् उपादेय उपादानभावः इति प्रश्नः तत्र एकं वक्तुं शक्यते खलु उभयोरपि साजात्यं वक्तव्यं चेत् भ्रमोऽपि भावविलक्षणः तदीयम् उपादानम् अज्ञानमपि भावविलक्षणं तदानीं प्रश्नो नास्ति अयं साजात्यमागतम् इत्युक्ते एतादृशी अवान्तरशङ्का न कर्तव्या कुतः अन्यः दोषो भवति कः दोषः भवति इत्युक्ते भ्रमस्य भावविलक्षणत्वं स्वीक्रियते चेत् इदानीं भ्रमे उपादेयत्वं न सम्भवति इति क्लेशः उपादेयत्वं भावस्यैव इति नियमः वर्तते पश्यन्तु उपादेयत्वम् इत्युक्ते उपादानकारणजन्यं यत् कार्यं तत् उपादेयम् उपादानकारणता निरूपितकारणता यत्र वर्तते सः उपादेयः उपादेयस्य भावत्वम् अपेक्षितम् तर्हि प्रकृते भवता इदं वक्तुं न शक्यते उपादानं तु भावविलक्षणम् इति कृत्वा उपादेयः भ्रमः अपि भावविलक्षणो भवतु इति वक्तुं न शक्यते भ्रमस्य यदि भावविलक्षणत्वं स्वीक्रियते भ्रमः यदि भावो न इति उच्यते तर्हि भ्रमस्य उपादेयत्वं न भवति भ्रमः उपादेयः न भवति पश्यन्तु उपादानं भावरूपं भवेत् इति यथा पूर्वपक्षिणां मनसि अस्ति तद्वत् उपादेयम् अपि भावरूपमेव भवेत् इति तस्य आग्रहः अस्ति अतः भ्रमस्य भाववैलक्षण्यमुक्त्वा तादृश भावविलक्षणभ्रमं प्रति भावविलक्षणमज्ञानमुपादानं भवतु इति अद्वैतिना वक्तुं न शक्यते इति आशयः अस्ति समाधानं किम् इत्युक्ते उपादानत्वे वा उपादेयत्वे वा भावत्वं प्रयोजकं न कस्य उपादानत्वं भवितुमर्हति कस्य उपादेयत्वं भवितुमर्हति इति प्रश्नः उपादानत्वे प्रयोजकं किम् उपादेयत्वे प्रयोजकं किम्
कः उपादेयः किम् उपादानम् इत्युक्ते भावत्वं तत्र प्रयोजकम् इति न मन्तव्यम्। भावत्वमस्ति चेदेव उपादानत्वं भवति, भावत्वमस्ति चेदेव उपादेयत्वं भवति इति नास्ति। भावत्वमस्ति चेदेव भावत्वमस्ति चेत् उपादानत्वेन उपादेयत्वेन च भवितव्यमिति कोऽपि नियमो नास्ति। व्यभिचारः अचिरादेव ग्रन्थकारेण प्रदर्श्यते। आत्मनि भावत्वं वर्तते, पश्यन्तु, आत्मनि भावत्वं वर्तते, किन्तु तस्य उपादेयत्वं नास्ति। तार्किकाणां मते आकाशादेः, आकाशः कालः दिक् इत्येतेषां भावत्वं वर्तते, किन्तु उपादेयत्वं नास्ति। उपादेयत्वम् इत्युक्ते कार्यत्वविशेषः। कार्यत्वम् इति व्यापको धर्मः, उपादेयत्वम् इति व्याप्यो धर्मः। येषां कार्यत्वमेव नास्ति तेषाम् उपादेयत्वं सुतरां न भवति। पश्यन्तु, आत्मनि भावत्वं वर्तते, किन्तु तस्य उपादेयत्वं नास्ति इति सर्वैः दार्शनिकैः स्वीकृतम्। इदानीम् आत्मनि भावत्वं वर्तते, किन्तु तस्य उपादानत्वम् अस्ति न वा इत्यत्र मतभेदाः अपि सन्ति। इदानीं पूर्वोक्तरीत्या ब्रह्मणः जगदुपादानत्वं यस्मिन् मते न स्वीक्रियते तादृशमपि एकं मतम् अस्ति खलु। तर्हि आत्मनः उपादानत्वे विप्रतिपत्तिर्वर्तते, आत्मनः उपादेयत्वं नास्ति इति तु सर्वैः स्वीकृतमेव। तर्हि भावत्वम् उपादानत्वे वा उपादेयत्वे वा न तन्त्रम्। अन्यथा आत्मनि भावत्वम् अस्ति इति कृत्वा आत्मनः उपादानत्वम् अपि भवेत्, उपादेयत्वम् अपि भवेत्, तथा नास्ति। तर्हि उपादानत्वे किं प्रयोजकम्, उपादेयत्वे किं प्रयोजकम्, अन्यत् किञ्चित् वक्तव्यम्। भावत्वं वा अभावत्वं वा इत्यस्य कोऽपि सम्बन्धो नास्ति। तदेव अत्र निरूपितमस्ति। अहं पंक्तिं पठामि। ननु भ्रमे भाव विलक्षण अज्ञानोपादानकत्वं न घटते। कुतः इत्युक्ते न प्रष्टव्यं, भाव विलक्षणत्वादेव। अतः मया आदौ उक्तं हेतुगर्भ विशेषणं तत्र पंक्तौ योजितम् अस्ति। भ्रमे अज्ञानोपादानकत्वं न घटते। कुतः? अज्ञानस्य भाव विलक्षणत्वं त्वया स्वीकृतम् इति कृत्वा। ननु भ्रमे भाव विलक्षण अज्ञानोपादानकत्वं न घटते इति प्रश्नः। मध्ये अवान्तरशङ्का भवितुमर्हति। भ्रमस्यापि भावविलक्षणत्वं भवतु, तदानीं घटते खलु। भ्रमस्यापि भावविलक्षणत्वं वर्तताम्, भ्रमोपादानस्य अज्ञानस्यापि भावविलक्षणत्वं भवतु, तदानीम् उपादानोपादेयभावः घटते खलु इति शङ्का। तस्याः शङ्कायाः समाधानार्थम् अग्रिमपङ्क्तिः वर्तते। संगतिः स्मर्तव्या। भ्रमस्य भावविलक्षणत्वे उपादेयत्व अयोगात्। भोः, कथंचित् पूर्वोक्त दोषं वारयितुं भवता भ्रमस्य भावविलक्षणत्वं स्वीक्रियतामिति उच्यते, किन्तु भ्रमस्य भावविलक्षणत्वं स्वीक्रियते चेत् भ्रमस्य उपादेयत्वमेव न स्यात् खलु। अतः तथा न वक्तव्यमित्याशयः। भ्रमस्य भावविलक्षणत्वे उपादेयत्व अयोगात्। कुतः? भावत्वे च भावोपादानकत्व नियमात्। भावत्वम् अस्ति चेदेव भावं प्रति उपादानत्वं संभवति। अयं नियमः तैः स्वीकृतः वर्तते। उपादानत्वे उपादेयत्वे वा भावत्वं प्रयोजकम् इति स्वीकृत्यैव अयं प्रश्नः कर्तुं शक्यते। इतः परं समाधानम् इति चेत् न। अज्ञानस्य भ्रमस्य च भावविलक्षणत्वे अपि उपादान उपादेय भाव उपपत्तेः। अज्ञानस्य भावविलक्षणत्वम् अस्त्येव। भवदुक्तप्रकारेण भ्रमस्यापि भावविलक्षणत्वं स्वीक्रियते चेदपि द्वयोः उपादानोपादेय भावः घटते एव। कुतः? न हि भावत्वम् उपादानत्वे उपादेयत्वे वा प्रयोजकम्। भावत्वम् अस्ति इत्येतावता उपादानत्वं भवति, उपादेयत्वं च भवति इति न। भावत्वम् उपादेयत्वे वा उपादानत्वे वा तन्त्रं न। कुतः? आत्मनि तददर्शनात्, आत्मनि तयोः अदर्शनात् आत्मनि उपादेयत्वं नास्ति इति तु सर्वसम्प्रतिपत्तिः वर्तते। आत्मनि उपादानत्वम् अस्ति न वा इत्यत्र विप्रतिपत्तिर्वर्तते। भावत्वं तु वर्तते। आत्मनः भावत्ववत्वे अपि उपादेयत्वं नास्ति, उपादानत्वं च विप्रतिपन्नम् इति कृत्वा
भावत्वम् उपादेयत्वे वा उपादानत्वे वा न तन्त्रम्। किं तर्हि तन्त्रम् इति प्रश्नः। तस्य उत्तरम् अग्रिमपङ्क्त्या अस्ति। किन्तु अन्वयीकारणत्वम् उपादानत्वे तन्त्रम्। यत् कारणं तादात्म्यसम्बन्धेन कार्ये अनुवर्तते तत् उपादानम् इति उच्यते। तादात्म्यसम्बन्धेन कार्यसम्बन्धि यत् कारणं तदेव उपादानम्। अन्वयी कारणम् इति तस्य एकं नाम। यत् कारणं कार्ये अनुवर्तते, यत् कारणं कार्ये अन्वयी वर्तते, कार्ये अपि अन्वयं प्राप्नोति, तत् उपादानकारणं। तर्हि उपादानत्वे किं तन्त्रं? बहूनि कारणानि सन्ति। कार्यस्य जननार्थं महती कारणसामग्री अपेक्षिता। तेषु बहुषु कारणेषु यत् कारणं कार्याकारेण अनुवर्तते, कार्येपि अनुवर्तते, कार्येपि तादात्म्यसम्बन्धेन अन्वितं भवति। तादात्म्यसम्बन्धेन इति अवश्यं स्वीकर्तव्यं। संयोगसम्बन्धेन तत्र घटोऽपि स्यात्, चक्रमपि स्यात्, तावता दण्डो वा दण्डोऽपि स्यात्, चक्रमपि स्यात्, किन्तु तावता दण्डः उपादानकारणमिति न। तत्र कपालद्वयम् इति नैयायिकानां मते, अस्माकं मते मृदेव उपादानकारणं। यतोहि तादात्म्यसम्बन्धेन तदेव कार्यसम्बन्धि कारणं वर्तते। अतः अन्वयीकारणत्वम् उपादानत्वे तन्त्रम्। अस्तु, उपादेयत्वे किं तन्त्रम्? किं कार्यम् उपादेयम् इति उच्यते? सादित्वम् उपादेयत्वे तन्त्रम्। सादित्वम् अस्ति चेत् तस्य उपादेयत्वं वर्तते, सादित्वं नास्ति चेत् तस्य उपादेयत्वं नास्ति। तर्हि किं जातं? भावत्वेन सह कोऽपि सम्बन्धो नास्ति। तदुभयञ्च न भावत्वनियतम्। उपादानत्वं वा उपादेयत्वं वा भावत्वनियतं नास्ति। इत्युक्ते भावत्वेन सह समव्याप्तिः कापि नास्ति। भावत्वम् अस्ति चेदेव उपादानत्वं भवति इति नास्ति। भावत्वं नास्ति चेत् उपादानत्वं नास्ति इत्यपि नास्ति। अयं तस्य अर्थः वर्तते। पश्यन्तु, इदं स्मरन्तु। न हि भावत्वम् उपादानत्वे उपादेयत्वे वा प्रयोजकम् आत्मनि तददर्शनात्, किन्तु अन्वयीकारणत्वम् उपादानत्वे तन्त्रम्, सादित्वम् उपादेयत्वे तन्त्रम्, तदुभयञ्च न भावत्वनियतम्। अतः उपादानोपादेय भावोऽपि न भावत्वनियतः। भावत्वं नास्ति चेदपि, अज्ञानस्य भावत्वं नास्ति, भ्रमस्य भावत्वं नास्ति चेदपि तयोः उपादानोपादेय भावः भवितुम् अर्हति। तदानीं झटिति प्रश्नः, तर्हि ध्वंसस्यापि सादित्वं वर्तते। ध्वंसस्य सादित्वं वर्तते चेत् ध्वंसस्य उपादेयत्वं स्यात्। नैयायिकाः इदम् अवश्यं प्रष्टुं शक्नुवन्ति। यतोहि नैयायिकानां मते ध्वंसः न उपादेयः, ध्वंसस्य समवायिकारणं किमपि नास्ति। अतः तार्किकैः झटिति प्रष्टुं शक्यते, सादित्वं यदि उपादेयत्वे प्रयोजकं तर्हि सादित्वं ध्वंसे वर्तते इति कृत्वा ध्वंसोऽपि उपादेयः स्यात्। ध्वंसनिरूपित उपादानकारणत्वं कुत्रचित् स्यात् इति प्रष्टुं शक्यते। उत्तरं किम्? इष्टापत्तिः। भवतां मते ध्वंसस्य समवायिकारणं नास्ति, भवतां मते अत्यन्ताभावादेः समवायिकारणं नास्ति, अस्माकं तु मते अविद्यायाः सकलजगदुपादानत्वं वर्तते। अतः ध्वंसस्यापि उपादेयत्वं स्यात् इत्युक्ते इष्टं। ध्वंसः अस्माकं मते उपादेयः एव। न चैवं ध्वंसस्याप्युपादेयत्वापत्तिः, इयम् आपत्तिरेव न, इष्टापत्तेः। आपत्तिरित्युक्ते मया यत् मम यत् अनिष्टं तत् खलु आपादनीयं। भवता अधुना यत् आपाद्यते तद् मम इष्टमेव चेत् सा आपत्तिरेव न इति। इष्टापत्तिः इत्युक्ते इदम् आपादनं मम इष्टम्, अयं मम पक्षे दोषो नास्ति इत्याशयः। प्रश्नः कथं? सादित्वम् उपादेयत्वे प्रयोजकं चेत् ध्वंसे सादित्वम् अस्ति इति कृत्वा ध्वंसस्य उपादेयत्वं स्यात्। स्यादिति किम्? अस्त्येव, ध्वंसस्य उपादेयत्वं वर्तते। अज्ञानमेव तत्र उपादानकारणम् इति मया स्वीक्रियते। इतः परं समीचीनः प्रश्नः अस्ति। पश्यन्तु, यदि भावविलक्षणस्यापि उपादानत्वं संभवति, यदि भावविलक्षणस्यापि उपादानत्वं संभवति इत्युक्ते यदि अभावस्य उपादानत्वम् उपादेयत्वं च संभवति, तर्हि भ्रमं प्रति
भावाभाव विलक्षणम अज्ञानम उपादान कारणत्वेन किमर्थं स्वीक्रियते? बाधक ज्ञानस्य यः प्रागभावो वर्तते खलु, सः बाधक ज्ञानस्य यः प्रागभावः स एव भ्रमस्य उपादान कारणं भवतु। इदानीं बाधक ज्ञान प्रागभावः कश्चिद् वर्तते इति सर्वेषां सम्मतिः अस्ति। अस्माभिः यादृशम् अज्ञानम् उच्यते तद् अज्ञानं तु विप्रतिपन्नं वर्तते। तादृशम् अज्ञानम् अस्ति न वा इत्यत्र प्रमाण विमर्शः इतोपि न कृतः वर्तते, किन्तु बाधक ज्ञान प्रागभावस्तु सर्वैरङ्गीकृतः। तर्हि तादृशः ज्ञान प्रागभावः एव भ्रमस्य तद्विषयस्य च उपादानं भवतु। अस्माभिः किं चिन्तितं नाम पूर्वपक्षी एवं वक्तुं शक्नोति। अस्माभिः किं चिन्तितम् इत्युक्ते प्रागभावस्य उपादानत्वं त्वया कुतः न स्वीक्रियते? प्रागभावस्य अभावरूपत्वात् उपादानत्वं वक्तव्यं चेत् भावत्वम् अपेक्षितम् इति कृत्वा भावरूपम् अज्ञानं त्वया तत्र उपादानत्वेन स्वीक्रियते इति अस्माभिः पूर्वपक्षिभिः चिन्त्यते। किन्तु अधुना भवता उक्तं भावत्वम् उपादानत्वे वा उपादेयत्वे वा तन्त्रं न, भावविलक्षणस्यापि उपादानत्वं भवितुम् अर्हति। तर्हि अहं पृच्छामि, बाधकज्ञान प्रागभावः एव भ्रमस्य उपादानं भवतु, भ्रमोपादानत्वेन अज्ञानं त्वया किमर्थं कल्प्यते इति एका समीचीना शंका वर्तते। ज्ञान प्रागभावस्यैव भ्रमोपादानत्वं भवितुमर्हति, किमर्थं तत्र भावाभाव विलक्षणम् अज्ञानम् एकं धर्मी कल्प्यते? पश्यन्तु, क्लेशः कः इत्युक्ते ज्ञान प्रागभावस्य भ्रमोपादानत्वं तेनापि कल्पनीयम्, अज्ञानस्य भ्रमोपादानत्वं मयापि कल्पनीयम्, किन्तु सः किं चिन्तयति? तस्मिन् मते लाघवं वर्तते। किं लाघवं वर्तते इत्युक्ते धर्मिणः कल्पना तेन न कर्तव्या वर्तते, धर्ममात्रस्य कल्पना तेन कर्तव्या वर्तते। ज्ञान प्रागभावस्तु सर्वैरङ्गीक्रियते। ज्ञान प्रागभावः कल्पनीयः न, ज्ञान प्रागभावः अङ्गीकृतः, तत्र भ्रमोपादानत्वम् इति धर्मः कल्पनीयः। अस्माभिः सिद्धान्तिभिस्तु अज्ञानमिति किञ्चित् कल्पनीयं, धर्मी अपि कल्पनीयः। तस्मिन् अज्ञाने भ्रमोपादानत्वम् इति धर्मोऽपि कल्पनीयः इति कल्पनाद्वयप्रयुक्तं गौरवं भवति खलु। अतः ज्ञानप्रागभावस्तु क्लृप्तः वर्तते, कल्पनीयो नास्ति। तर्हि ज्ञानक्लृप्तस्य ज्ञानप्रागभावस्यैव उपादानत्वं वक्तुं शक्यते। कदा वक्तुं न शक्येत? भावस्यैव उपादानत्वम् इति नियमः यदि स्यात् तर्हि ज्ञानप्रागभावस्य उपादानत्वं वक्तुं न शक्येत। किन्तु भवता उक्तं भावत्वम् उपादानत्वे प्रयोजकं न, तर्हि इदानीं ज्ञानप्रागभावस्य क्लृप्तस्यैव भ्रमोपादानत्वं स्वीक्रियताम्। किमर्थम्? अज्ञानम् इति कश्चित् धर्मी कल्पनीयः, तस्मिन् भ्रमोपादानत्वं कल्पनीयम् इति सर्वोऽपि क्लेशः कुतः इति प्रश्नकर्तुः आशयः। तत्र समाधानम् उच्यते, भोः प्रागभावस्य प्रतियोगिजनकत्वमेव क्लुप्तमस्ति, प्रागभावस्य प्रतियोगिजनकत्वं क्लुप्तमस्ति। भवता किमुच्यते? अज्ञानं मया कल्प्यते इति। अज्ञानं न कल्प्यते, अज्ञानम् अपि श्रुत्या सिद्धम् एव वर्तते। अज्ञानं मया न कल्प्यते, अज्ञानं श्रुत्या सिद्धं वर्तते। एतावत् पर्यन्तं प्रमाणोपन्यासः न कृतः इति अन्यदेतत्, किन्तु इतः परं यानि प्रकरणानि सन्ति, भावरूपे अज्ञाने प्रत्यक्षप्रमाणं, भावरूपे अज्ञाने अनुमानं, भावरूपे अर्थापत्तिः, श्रुतिः इति प्रमाणानि उपन्यस्यन्ते अस्माभिः। धर्मी कल्पना अस्माकं मते अपि नास्ति। भवतां मते कः क्लेशः इत्युक्ते प्रागभावस्य प्रतियोगिमात्रजनकत्वम् इति त्वया स्वीकृतमस्ति। इदानीं तु नूतनं किञ्चित् कल्पयितुम् इच्छति इति क्लेशः। पश्यन्तु, आचार्य क्लृप्तं नाम सिद्धं, क्लृप्तं नाम सिद्धं, कल्पनीयम् इत्यस्य अपोजिट्। क्लृप्तं सिद्धम् इत्युक्ते प्रमाणसिद्धं, कल्पनीयम् इत्युक्ते अर्थापत्तिप्रमाणेन इतः परम् अन्यथानुपपत्त्या कल्पनीयं, न क्लृप्तं। क्लृप्तं नाम सिद्धं, सिद्धम् इत्युक्ते प्रमाणसिद्धम्। एवं पश्यन्तु, प्रागभावस्य उपादानत्वं भवतु इति त्वया उच्यते। भोः प्रागभावस्य कारणत्वमेव नास्ति, कारणत्वमेव नास्ति चेत् उपादानत्वं दूरनिरस्तम् इति ग्रन्थकाराः वदन्ति। आदौ कारणत्वं सिद्ध्यति चेत् अनन्तरं तद् उपादानकारणं वा निमित्तकारणं वा इति चर्चा कर्तुं शक्यते।
प्रागभावस्य तावत् कारणत्वमेव नास्ति, उपादानत्वम् इति कथम् आशङ्का कर्तुं शक्यते इति आशयेन पङ्क्तिः वर्तते। न चैवं ज्ञानप्रागभावस्यैव भ्रमोपादानत्वमस्तु। न चैवमिति वाच्यमित्यत्र अन्वयं कुर्वन्तु। प्रश्नः कथं योजनीयः? ज्ञानप्रागभावस्यैव भ्रमोपादानत्वम् अस्तु, किम् अभावविलक्षण अज्ञान उपादानकल्पनया अथवा कल्पनेन इति प्रश्नः। इति न च वाच्यम्। कुतः? प्रागभावस्य प्रतियोगिमात्रजनकत्वनियमेन भ्रमं प्रति जनकत्वस्य अपि असिद्धेः। भोः, प्रागभावस्य प्रतियोगिमात्रजनकत्वम् इति तव सिद्धान्तेऽपि वर्तते, मयापि तदङ्गीकर्तुं शक्यते। भ्रमं प्रति तु कारणत्वमेव न सिद्धम्। कारणत्वमेव यस्य नास्ति तस्य उपादानत्वशङ्का कर्तुं शक्यते वा? प्रथमतः कारणत्वं वक्तव्यम्, अनन्तरं तद् निमित्तकारणं वा उपादानकारणं वा इति चिन्तनीयं। कारणत्वं व्यापको धर्मः नास्ति चेत् व्याप्यम् उपादानत्वं न भवति इति आशयः। प्रागभावस्य प्रतियोगिमात्रजनकत्वनियमेन भ्रमं प्रति जनकत्वस्य अपि असिद्धेः तद्विशेषरूप उपादानत्वस्यैव दूरनिरस्तत्वात्। जनकत्वं कारणत्वम् इति सामान्यो धर्मः, उपादानत्वम् इति विशेषो धर्मः। जनकत्वं व्यापको धर्मः, उपादानत्वं व्याप्यं। व्यापकधर्मः एव नास्ति चेत् व्याप्यं भवतु इति कथं? तद्दूरनिरस्तम् इति आशयः। अतः सद्विलक्षणयोः अज्ञानभ्रमयोः युक्तः उपादान उपादेय भावः। भ्रमस्य च सद्विलक्षणत्वम् उक्तं वक्ष्यते च। इदं कुत्र वक्ष्यते इत्युक्ते आविद्यकरजतोत्पत्तिप्रकरणम् एकं वर्तते, भ्रमस्थले वृत्तिद्वयोपपत्तिप्रकरणं वर्तते, तत्र इदं सर्वं वक्ष्यते। कुत्र उक्तम् इति तु अहं न सम्यक् स्मरामि। प्राक् उक्तमिति उच्यते, कुत्र उक्तमिति न स्मर्यते मया। अतः सद्विलक्षणयोः अज्ञानभ्रमयोः युक्तः उपादानोपादेय भावः, भ्रमस्य च सद्विलक्षणत्वम् उक्तं वक्ष्यते च। बालबोधिनी कार्ये बालबोधिन्यां भ्रमस्य च सद्विलक्षणत्वम् उक्तम् अज्ञान प्रथम लक्षण निरूपणे। प्रथमलक्षणे एव उक्तं वा? अस्माभिः पठितं खलु, तत् कुत्र उक्तम्? उपपादिश्यते च अनिर्वचनीयतावादे ख्यातिवाद अन्यथा अनुपपत्ति प्रकरणे च। एवम्, अनिर्वचनीयतावादः इत्युक्ते मया यत् प्रकरणम् उक्तं तदेव, तत्रैव अस्ति। इदानीम् अन्यः प्रश्नः। कः प्रश्नः इत्युक्ते एतावत्पर्यन्तं किं सिद्धं? भावाभावविलक्षणम् अज्ञानं, भ्रमस्य तद्विषयस्य च उपादानम् इति सिद्धं खलु। एतदुपरि प्रश्नः। मृत् घटस्य उपादानम्, अतः मृद्घटः इति प्रतीयते। मृदनुविद्धतया घटः प्रतीयते। भवदुक्तप्रकारेण अविद्या अज्ञानं यदि भ्रमस्य उपादानं, तर्हि अविद्या भ्रमः इति कुतः न प्रतीयते इति प्रश्नः। उपादान अनुविद्धतया उपादेयस्य प्रतीतिर्भवेत् खलु। मृद्घटः इति प्रतीयते, सामानाधिकरण्येन निर्देशः अस्ति। कुतः? मृत् घटस्य उपादानम् उपादानम् उपादेये अनुविद्धं वर्तते, तादात्म्य सम्बन्धेन वर्तते। अतः मृद्घटः इति यथा प्रतीयते तद्वत् भवदुक्तप्रकारेण यदि अज्ञानं भ्रमस्य उपादानं, तर्हि अज्ञानं भ्रमः इति कुतः न प्रतीयते इति प्रश्नः। वस्तुतः प्रश्नः समीचीनो नास्ति। उपादानम् उपादेयेन सह तादात्म्यसम्बन्धेन सम्बद्धं भवेत्, प्रतीयेत इति आग्रहः अस्ति वा? यत् यदुपादानं तत् तदनुविद्धं भवेत्, तत् सम्यक्। उपादानोपादेययोः तादात्म्यं भवेत् इति सम्यक्, उपादानानुविद्धम् उपादेयं भवेत् इति सम्यक्। प्रतीयेत इति कः आग्रहः? बहुत्र स्थलानि सन्ति यत्र उपादानोपादेय भावः आवयोः सम्मतः वर्तते, किन्तु तत्र एतादृशी प्रतीतिः नास्ति। घटरूपस्य समवायिकारणं किं? घटः। घटरूपस्य उपादानं घटः, किन्तु रूपं घटः इति प्रतीयते वा? न प्रतीयते। इत्युक्ते उपादानोपादेय भावो वर्तते चेत् उपादान अनुविद्धतया एव उपादेयं प्रतीयेत इति नास्ति। कश्चित् केनचित् धर्मेण तत्र
किम् अनुवेधः किं प्रत्येतव्यः इत्युक्ते तर्हि प्रकृते अज्ञानं घटस्य उपादानम् अथवा अज्ञानं भ्रमस्य उपादानं तत्र जडत्वेन प्रतीयतां। घटो जडः इति न प्रतीयते वा? यथा तत्र घटः सन् इति प्रतीयते इत्यत्र अधिष्ठानसत्तानुवेधः इति उच्यते, तद्वत् प्रकृते घटस्य भ्रमस्य वा उपादानं यदि अज्ञानं, तर्हि अज्ञानगतं किं तत्र अनुवर्तते, किं तत्र प्रतीयते? अनुवर्तते इत्यत्र क्लेशो नास्ति। किं प्रतीयते? जडत्वं प्रतीयते इति वक्तुं शक्यते। तर्हि कः नियमः अस्ति? उपादानानुविद्धम् उपादेयं भवेत्, किन्तु प्रतीयेत इति नियमो नास्ति इति तत्र स्थलद्वयं प्रदर्श्य ग्रन्थकारेण समाधानं क्रियते। पश्यन्तु, न च एवम् अज्ञान अनुविद्धतया भ्रमस्य प्रतीत्यापत्तिः। प्रश्नः कः? अज्ञानं यदि भ्रमोपादानं स्यात् तर्हि भ्रमस्य प्रतीतिः कीदृशी भवेत्? अज्ञान अनुविद्धतया भ्रमस्य प्रतीतिः स्यात् इति आपादनम्। इत्युक्ते अज्ञानं भ्रमः इति वा भ्रमः अज्ञानम् इति वा प्रतीतिः स्यादिति। प्रतीतिर्नास्ति इत्यपि न। तत्र पश्यन्तु, अध्यासभाष्ये भगवत्पादैरुक्तं किमुक्तं? तमेदम् एवं लक्षणम् अध्यासं पंडिता अविद्येति मन्यन्ते इति अस्ति। तर्हि अध्यासः अविद्या इति पंडिताः वदन्ति इति अस्ति। सम्यक् वा? सर्वैः पंडितानां प्रतीतिरस्ति वा? प्रतीयेत इति वस्तुतः आग्रहो नास्ति, किन्तु यदि आग्रहः अस्ति तर्हि भगवत्पादैः तदपि प्रतिपादितं वर्तते इति वदामि। न च एवम् अज्ञानानुविद्धतया भ्रमस्य प्रतीत्यापत्तिः मृदनुविद्धतया घटस्य इव इति वाच्यम् इति न च वाच्यम्। कुतः? यत् यदुपादानकं तत् तदनुविद्धतयैव प्रतीयेत इति व्याप्तिर्नास्ति इति व्याप्त्यसिद्धेः। व्याप्तिः कीदृशी भवेत्? यत् यदुपादानकं तत् तदनुविद्धम्, एतावत् सम्यक्, किन्तु तदनुविद्धतयैव प्रतीयेत इति प्रतीत्यापादनं तु न युक्तम् इति व्याप्त्यसिद्धेः। कुतः? न हि घटोपादानकं रूपं घटः इति प्रतीयते। घटरूपस्य घटः उपादानं, किन्तु रूपं घटः इति प्रतीयते वा? न प्रतीयते। न हि घटोपादानकं रूपं घटः इति प्रतीयते, किञ्च अस्माकं मते इति न, अन्येषां वादिनामपि मते द्व्यणुकं त्रणुकस्य उपादानम् अथवा प्रकृतिः महदादीनाम् उपादानं, महत् प्रकृतिः इति प्रतीयते वा? त्रणुकं द्व्यणुकम् इति प्रतीयते वा? तथा कोऽपि नियमो नास्ति इति ज्ञातव्यम्। प्रकृतिद्व्यणुकाद्यनुविद्धतया प्रतीतेः परैरपि अनभ्युपगमात् अन्यैरपि तादृशी प्रतीतिरपेक्षिता इति न स्वीक्रियते। केनचित् धर्मेण तदनुवेधस्तु प्रकृतेऽपि इष्टः। कश्चित् केनचित् धर्मेण प्रतीतिर्भवेत् इत्युक्ते प्रकृते भ्रमो जडः इति वा भवतु, किञ्चित् कश्चित् धर्मः तु अनुवर्तते, क्लेशो नास्ति। केनचित् धर्मेण तदनुवेधस्तु प्रकृतेऽपि इष्टः इति एकः विचारः जातः। इदानीम् अन्तिमः प्रश्नः। घट रूपस्य उपादानं घटः अस्ति घटः इति मया न ज्ञातम्। घट रूपस्य उपादानम् अस्माभिः घट इति एवं। कः क्लेशः तत्र? घटरूपस्य घटः उपादानम् इत्यत्र घटरूपं घटे घटयोर्मध्ये तादात्म्यसम्बन्धः अस्ति, समवायसम्बन्धः अस्ति। न समवायः इति तार्किकाणाम्, अस्माकं तु तादात्म्यम्। अतः घटरूपं प्रति घटः समवायिकारणमिति तैरुच्यते। तैः यत्र समवायिकारणमिति व्यवहारः क्रियते, अस्माभिः उपादानकारणमिति व्यवहारः क्रियते। क्लेशो नास्ति। घटरूपस्य घटः उपादानमिति सम्यकेव। इदानीं प्रकारान्तरेण एकः प्रश्नः अस्ति। इदानीं प्रायः प्रश्नद्वयमेव अवशिष्टमस्ति अस्मिन् लक्षणे। कस्मिंश्चित् अज्ञाने अव्याप्तिशङ्का वर्तते। किमस्ति इत्युक्ते एकः प्रश्नः अस्ति, तार्किकाणां मते गुणे गुणं न वर्तते। गुणे गुणानङ्गीकारात्। किन्तु अस्माकं मते गुणम् अपि तार्किकैः अङ्गीकृतं गुणे अपि त्रिगुणात्मकता तु वर्तते एव। तार्किकाणां गुणत्वम् अन्यादृशम्
अस्माकं त्रिगुणाः इत्यत्र यो गुणः सः अन्यः, परिभाषा एव अन्या। हाँ, सो तार्किकैः अङ्गीकृतं गुणे अस्माकं त्रिगुणात्मकता तु वर्तते एव। वर्तते एव। न तदपि अन्यत्, तार्किकैः यादृशं गुणत्वं स्वीकृतं हम्म, तादृशोऽपि गुणः गुणे वर्तते इति मीमांसकाः वदन्ति। गुणे गुणः अङ्गीक्रियते मीमांसकैः। तार्किकपरिभाषा त्रिगुणं त्यजन्तु। इदानीं कति गुणाः सन्ति इत्युक्ते 24 गुणाः सन्ति इत्युक्ते इयं संख्या गुणे वर्तते खलु इति। तार्किकैः तत्र काञ्चित् परिभाषां किमपि परिष्कारादिकं कृत्वा अनेन सम्बन्धेन इदं वर्तते इति किञ्चित् समाधानं कृतं, किन्तु अस्माकं इत्युक्ते मीमांसकानां मते, पूर्वमीमांसकैः तु गुणे गुणः अङ्गीकृतः तार्किकपरिभाषाम् अनुसृत्यापि। इदानीं कः प्रश्नः इत्युक्ते यावन्ति ज्ञानानि तावन्ति अज्ञानानि इति कश्चित् पक्षः अस्ति, नाना अज्ञानपक्षः। यावन्ति ज्ञानानि तावन्ति तन्निवर्त्यानि अज्ञानानि इति पक्षः अस्ति। तत् पक्षं तं पक्षम् आदाय एकः प्रश्नः कर्तुं शक्यते। किञ्चित् अज्ञानं वर्तते, तदज्ञानं भ्रमं नैव उत्पादयति, भ्रमोत्पत्तेः प्राक् एव प्रमा उत्पन्ना, तया प्रमया अस्य अज्ञानस्य निवृत्तिर्जाता। भ्रम अपूर्वक प्रमा काचित् उत्पन्ना सम्भाव्यते खलु। सर्वत्र आदौ भ्रमः एव उत्पद्येत अनन्तरमेव प्रमा इति किमपि नास्ति। मम पुरतः इदानीं चषकः वर्तते, चषकः एव, तत्र कोऽपि भ्रमः आदौ उत्पद्यते अनन्तरमेव प्रमा उत्पद्यते इति नास्ति। तर्हि भ्रम अपूर्वक प्रमा निवर्त्यं किञ्चित् अज्ञानं वर्तते। इदानीम् अस्मिन् अज्ञाने अनेन अज्ञानेन भ्रमः नैव उत्पादितः खलु, तर्हि भ्रमोपादानत्वं नैव आगतं तस्मिन् अज्ञाने इति प्रश्नः। समाधानं सरलं। भ्रमोपादानत्वम् इत्यस्य भ्रमोपादानत्वयोग्यत्वम् इत्यर्थः। योग्यत्वं तु वर्तते, किञ्चित् कारणसामग्री नासीत् इति कृत्वा भ्रमोपादानत्वं न जातं, तत् भ्रमोपादानं न अभूत्, तद् अज्ञानमिति कृत्वा भ्रमोपादानत्वयोग्यत्वं तत्र नास्ति इति न। भ्रमोपादानत्वयोग्यत्वम् अज्ञानस्य लक्षणं तत्तु तत्राप्यस्ति इति एका शङ्का। समाधानञ्च न च यावन्ति ज्ञानानि तावन्ति अज्ञानानि इति पक्षे भ्रम अपूर्वक प्रमा निवर्त्ये अज्ञाने अव्याप्तिः। सम्यक् भ्रम अपूर्वक प्रमा निवर्त्यम् अज्ञानम् इत्यनेन किं विवक्षितम् इत्युक्ते अज्ञानं भ्रमम् अनुत्पाद्यैव प्रमया निवृत्तम् इति। तर्हि तादृशम् अज्ञानं, तादृशे अज्ञाने भ्रमोपादानत्वं नास्ति इति कृत्वा, लक्षणं नास्ति इति कृत्वा अव्याप्तिः खलु इति न च वाच्यं। कुतः? भ्रमोपादानता योग्यत्वस्य विवक्षितत्वात्। भ्रमोपादानत्व योग्यत्वमेव लक्षणं भोः, तत्रापि योग्यता वर्तते। सहकारी वैकल्यात् कार्य अनुदये अपि योग्यता अनपायात्। सहकारी कारणं न लब्धम् इति कृत्वा तेन अज्ञानेन भ्रमः न उत्पादितः इत्येतावता तस्मिन् अज्ञाने भ्रमोपादानत्व योग्यत्वं नास्ति इति न। सहकारी कारणं लभ्यते स्म चेत् तेन अज्ञानेन भ्रमः उत्पादितः स्यादेव। सहकारी वैकल्यात् कार्य अनुदये अपि योग्यतायाः अनपायात्। किन्तु इदानीं योग्यत्वघटितं लक्षणम् उच्यते चेत् तत्र योग्यतावच्छेदकं वक्तव्यं। योग्यत्वं कथं ज्ञातव्यं? योग्यतावच्छेदकरूपं वक्तव्यं खलु इति प्रश्नः। तत्र अस्माकं पुस्तके तत्र प्रिंटिंग मिस्टेक् अस्ति, मुद्रणदोषः अस्ति। किं जातम्? अथ योग्यतावच्छेदकरूपपरिचये कथं तद्ग्रहणम् इति अस्ति, किन्तु वस्तुतः किं भवेत्? अथ योग्यतावच्छेदकरूप अपरिचये। योग्यतावच्छेदकस्य रूपस्य यावत्पर्यन्तं परिचयः न क्रियते तावत्पर्यन्तम् इदं भ्रमोपादानत्व योग्यं न वा इति कथं मया ज्ञातव्यं? तर्हि योग्यतावच्छेदकरूपं वक्तव्यं त्वया इति आशयेन जिज्ञासया अयं प्रश्नः वर्तते। अथ योग्यतावच्छेदकरूप अपरिचये कथं तद्ग्रहणम्? एवमेव पंक्तिर्भवेत्। योग्यतावच्छेदकरूपपरिचये इति दुष्टः पाठः, अपरिचये इति अपेक्षितम्। अथ योग्यतावच्छेदकरूप अपरिचये
कथं तद्ग्रहणं तर्हि योग्यतावच्छेदकं किम् इति प्रश्नः उत्तरं प्रथमलक्षणस्यैव योग्यतावच्छेदकत्वात् भ्रमोपादानत्वयोग्यत्वं कुत्र वर्तते यत्र अनादिभावत्वे सति ज्ञाननिवर्त्यत्वं वर्तते यत् प्रथमं लक्षणमुक्तं तदेव अत्र योग्यतावच्छेदकम् इति स्वीकर्तुं शक्यते किन्तु अयं प्रश्नः समाधानं च कस्मिन् पक्षे यावन्ति ज्ञानानि तावन्ति अज्ञानानि इति पक्षः स्वीक्रियते चेदेव इयम् अव्याप्तिः उपपादयितुं शक्यते यदि तु एकमेव अज्ञानम् इति पक्षः स्वीक्रियते एकम् अज्ञानम् इत्यपि पक्षः अस्ति तर्हि तस्य अज्ञानस्य भ्रमोपादानत्वं तु वर्तते एव तत्र इयम् आपत्तिरेव कर्तुं न शक्यते एकम् एव अज्ञानम् इति पक्षे तु तत्र भ्रमोपादानत्वम् अक्षतमेव इत्युक्ते वर्तते एव कश्चित् भ्रमो जातः चेत् तस्य भ्रमस्य तदेव एकमेव खलु अज्ञानं तदेव अज्ञानं सर्वस्यापि भ्रमस्य उपादानं तत्र क्लेशो नास्ति किन्तु अन्यः प्रश्नः आयाति तर्हि शुक्तिज्ञानेन कस्य निवृत्तिः क्रियते एकमेव अज्ञानं खलु शुक्तिरूप्य भ्रमो जातः तस्य भ्रमस्य उपादानम् एकम् अज्ञानम् इदानीम् अधिष्ठानप्रमा अपि जाता इत्युक्ते शुक्तिज्ञानं जातम् इदानीम् अधिष्ठानप्रमया अज्ञानस्य निवृत्तिः कर्तव्या न वा क्रियते चेत् तदानीमेव मोक्षः भवेत् सद्यो मुक्तिः इति उच्यते शुक्तिज्ञानेन सद्यः तत्काले एव मोक्षः स्यात् खलु यदि एकमेव अज्ञानमिति पक्षः स्वीक्रियते तर्हि एतादृशः प्रश्नः अस्ति तस्य उत्तरं किमित्युक्ते तथा नास्ति शुक्तिज्ञानेन मूलाज्ञानमिति यद्वर्तते एकम् अज्ञानमिति यद्वर्तते तस्य नाशः न क्रियते केनचित् अंशेन एव नाशः क्रियते अवस्थाविशेषस्य नाशः क्रियते न तु अज्ञानस्य नाशः क्रियते तस्मिन् पक्षे तथैव उपपादनीयम् अन्यथा शुक्तिज्ञानेनैव मोक्षः स्यात् चेत् किमर्थं वेदान्तपठनं कश्चित् भ्रमो जातः अनन्तरम् अधिष्ठानप्रमा उत्पन्ना मुक्तो जातः इति न भवति खलु अतः किं वदन्ति पश्यन्तु प्रश्नं पठामि न चैवं शुक्तिज्ञानेन न एकमेव अज्ञानमिति पक्षे तु तत्र भ्रमोपादानत्वम् अक्षतमेव न चैवं शुक्तिज्ञानेनैव अज्ञाननाशे मोक्षापत्तिः शुक्तिज्ञानेन एव अज्ञानं नष्टं चेत् मोक्षापत्तिः किल इति न च वाच्यं कुतः तस्य शुक्तिज्ञानस्य अवस्थाविशेषनाशकत्व अङ्गीकारात् अज्ञानस्य कश्चिदंशः एव नश्यति अवस्थाविशेषो नश्यति समग्रम् अज्ञानं न नश्यति इदं तु इह विस्तरेण न उपपादितं वर्तते अत्र किञ्चित् एडवर्टाइजमेंट रूपेण अस्ति व्युत्पादितं च एतदस्माभिः सिद्धान्तबिन्दौ इत्युक्ते मया अन्योपि ग्रन्थः रचितो वर्तते तत्र इयं प्रक्रिया विस्तरेण उपपादिता वर्तते संक्षेपेण ज्ञातव्यं चेत् बालबोधिन्यां तत् कोटिंग वर्तते शुक्तिप्रमाविरह विशिष्टमूलाज्ञानमेव शुक्तिर्न भाति इत्यादि व्यवहार नियामकम् शुक्तिप्रमायाम् उत्पन्नायां मूलाज्ञानस्य विद्यमानत्वे अपि शुक्तिर्न भाति इति व्यवहारो न भवति अतः शुक्तिप्रमा शुक्तिर्न भाति इति व्यवहारस्य निवर्तिका अवस्थाविशेषस्य निवर्तिका इत्युक्ते शुक्तिर्न भाति इति व्यवहारस्य निवर्तिका भवति शुक्तिप्रमा मूलाज्ञानस्य निवर्तिका न भवति अतः शुक्तिप्रमया मूलाज्ञाने अनिवृत्ते न सद्यो मोक्षापत्तिः इति तत्र सिद्धान्तबिन्दौ निरूपितम् अवस्थाविशेषस्य निवृत्तिं करोति शुक्तिज्ञानेन अवस्थाविशेषो निवर्तते इत्युक्ते तादृशो व्यवहारः निवर्तते शुक्तिप्रमया मूलाज्ञानं न निवर्तते अतः शुक्तिज्ञानेन मोक्षो भवति इति आपत्तिः न कार्या इति अस्ति इदं जातं तृतीयं लक्षणमपि जातं पुनरपि द्वितीयम् एकवारं स्मारयन्ति अहं चिन्तयामि कुतः स्मारयन्ति इत्युक्ते पूर्वं प्रसङ्गादुक्तम् इदानीं तु एतदुपरि अपि न्यायामृतकारैः केचन दोषाः आक्षिप्ताः स्युः अतः केवलं स्मारयित्वा तत्र वाग्व्यापाराद् विरमन्ति आचार्याः ज्ञानत्वेन रूपेण साक्षात् ज्ञाननिवर्त्यत्वं वा तल्लक्षणम् इति च प्रागुक्तमेव तस्मात् न अविद्यालक्षण असंभवः अविद्यालक्षणमस्त्येव निर्दुष्टमेव अविद्यालक्षणमेव न संभवति इति न्यायामृतकारैर्यदुक्तं तन्न तस्मात्
न अविद्यालक्षणासंभवः इति सर्वम् अवदातं, सर्वं सुस्थिरं, सर्वं दोषरहितं, सर्वम् अखण्डितम्। अवदातम् इत्युक्ते अखण्डितम् इति अद्वैतसिद्धौ अविद्यालक्षणोपपत्तिः। इतः परं श्वः प्रतिकर्मव्यवस्थोपपत्तिः इति प्रकरणं वर्तते। तत्प्रकरणं श्वः आरभ्य पठनीयं। वस्तुतः तद्दीर्घं प्रकरणं, किन्तु महान् क्लेशो नास्ति। पङ्क्तयः सुलभाः सन्ति, प्रश्नाः अपि सुलभाः, उत्तरमपि सुलभं। तत्पठनात् प्राक् किञ्चित् परिभाषा प्रक्रियां, ज्ञानोत्पत्तिप्रक्रिया वर्तते खलु, सा प्रक्रिया, वृत्तेः प्रयोजनं। प्रक्रिया इत्युक्ते प्रत्यक्षप्रमाणे प्रत्यक्षपरिच्छेदे या प्रक्रिया निरूपिता सा द्रष्टव्या। अनन्तरं विषयपरिच्छेदे सम्बन्धार्थावृत्तिः, आवरण अभिभवार्थावृत्तिः इति पक्षौ स्थापितौ तौ द्रष्टव्यौ। अथवा सिद्धान्तलेशसङ्ग्रहे पक्षत्रयमपि अस्ति। अभेदाभिव्यक्त्यर्थावृत्तिः, सम्बन्धार्थावृत्तिः, आवरणाभिभवार्थावृत्तिः। एतत् पक्षत्रयम् उपजीव्यैव सर्वोऽपि विचारः प्रतिकर्मव्यवस्थोपपत्तिप्रकरणे कृतः अस्ति। अतः तत् किञ्चित् अवलोक्य आगच्छन्ति चेत् झटिति अर्थावगमो भवेत्। तत्रापि एकं सौकर्यं वर्तते। प्रतिकर्मव्यवस्थोपपत्तिप्रकरणं भवन्तः पश्यन्तु। आदौ स्वकीया प्रक्रिया विस्तरेण निरूपिता, अनन्तरं प्रश्नाः कृताः, समाधानं च उक्तम्, अन्ते पुनः अयं निष्कर्षः इति निष्कृष्टा प्रक्रिया निरूपिता वर्तते। अतः तत्र सन्देहस्य अवकाशो यथा न स्यात् तथा प्रकरणम् अस्ति। तेन वेदान्तदृष्ट्या ज्ञानोत्पत्तिप्रक्रिया तत्तत् स्थले कीदृशी वर्तते इति सम्यक् अवगन्तुं शक्यते। तादृशम् एकं प्रकरणम् अस्ति। तत् श्वः आरभ्य, श्वः एव, अनन्तरं तु सोमवासरे, किन्तु श्वः आरभ्य तत् प्रकरणं पठनीयमस्ति। तर्हि अद्य समापयामः। कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्यते, अन्यथा श्वः। आचार्य, ह्यस्तने कक्षायां धारावाहिक अविद्यावृत्ति आचार्य स्वीकृतम्। अविद्यावृत्ति उपहित चैतन्य साक्षिणः यत् परिभाषा अस्ति तत्। एवं तत्र प्रलयकाले अपि अविद्यावृत्ति अङ्गीकृता। तद् नाङ्गीकृता इति मया साक्षात् पङ्क्तिः दृष्टा अस्ति लघुचन्द्रिकायां। प्रलयकाले अविद्यावृत्तिर्नास्ति, सा पङ्क्तिः तत्र सुषुप्त्यवस्थायां, सुषुप्तिम् अधिकृत्य वर्तते। सुषुप्त्यवस्थायां वा, जागरित अवस्थायां वा, स्वप्नावस्थायां वा अतिसूक्ष्म अविद्यावृत्तिः सर्वदा अनुवर्तते इति अस्ति। प्रलयकाले नानुवर्तते इति मया पङ्क्तिः दृष्टा अस्ति। अतः अहम् उक्तवान्, एकत्र अविद्योपहितं चैतन्यम् इत्यपि लिखितम्, एकत्र अविद्यावृत्त्युपहितम् इत्यपि लिखितं। तत्र विरोधपरिहारः कथं कर्तव्यः इति तु शास्त्रिणः मया प्रष्टव्याः सन्ति। अच्छा, एकः अपरः प्रश्नः अस्ति। कपालद्वयम् अस्माभिः उच्यते, कपालद्वयं घटस्य प्रध्वंसस्य अधिकरणम् अस्ति। कपालं नाम किं? कपालद्वयं तत्र घटः कथं निर्मीयते इति दृष्टमस्ति वा? मृत्पिण्ड अस्ति चक्रे, तत्र चक्रे स्थाप्यते। अनन्तरम् अन्ते तस्य आकारदानं यदा समाप्यते तदानीं कुलालः किं करोति? रज्जुं स्वीकृत्य, तच्चक्रं तु चक्रभ्रमणं तु प्रचलत्येव। रज्जुं स्वीकृत्य ततः उद्धरति। सम्यक्। तत्र अधः एकं छिद्रम् अवशिष्यते। अन्यां काञ्चित् मृत् स्वीकृत्य तच्छिद्रं क्लोस् करोति। तद्वितीयं कपालम्। उपरि विद्यमानं कपालं नाम एवं 50-50% कपालम् इति नास्ति। तो यदा ध्वंसः भवति तदा द्विखण्डात्मकं घटम् अवशिष्टं भवति। तथा किमपि नास्ति। एक अत एव आरम्भवादप्रक्रिया तादृशस्थले सम्यक् नास्ति इति। ध्वंसः क्रियते, चूर्णमपि भवेत् कदाचित्। इत्युक्ते अवयविनः अपि नाशः अस्ति, कपालस्यापि नाशः अस्ति, कापालिकायाः अपि नाशः अस्ति। अतः क्लेशः एव। खण्डद्वयमेव भवेत् इति नियन्तुं न शक्यते। अस्तु, तर्हि समापयामः।
मायाकल्पितमात्रता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय